श्रीमद् रामायणे सुन्दरकाण्डे चतुर्थः सर्गः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेतपादं सव्यं च शत्रूणां सतु मूर्धनि प्रविष्टसत्त्वसम्पन्नः निशायां मारुतात्मजः स महापदमास्ताय मुक्तपुष्पविराजितं ततस्तु तां पुरीं लङ्कां रम्याम् अभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमुख्यैः पुरी रम्या बभास द्यौरिवाम्बुदैः प्रज्ज्वाल तदा लङ्का रक्षोगणगृहैः शुभैः शिदाभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्तं चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्राव मधुरं गीतं त्रिस्थानस्वरभूषितं श्रीणां मदसमृद्धानां दिवि चाप्सरसाम् इव शुश्राव काञ्चीनिनदं नूपुराणां च निस्वनं सोपाननिनदां चैव भवनेषु महात्मनाम् आस्फोटितनिनादां च श्वेलितां च ततस्ततः शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतां चैव यातु दानान् ददर्शसः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षोबलं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तदा कूडमुद्गरपाणिं च दण्डायुधधरानपि एकाक्षान् एककर्णां च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रां च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तां च विचित्रकवचोज्ज्वलान् नादिस्थूलान् नादिकृशान् नादिदीर्घादिह्रस्वकान् नादिगौरान् नादिकृष्णान् नादिकुब्जान्न वामनान् विरूपान् बहुरूपां च सुरूपां च सुवर्चसः पदाकात्मजिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधां चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तां च ददर्श स महाकपिः स्रग्विनस्त्वनुलिप्तां च वराभरणभूषितान्
नानावेशसमायुक्तान् यदा स्वैरगतान् बहून् तीक्ष्णशूलधरां चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यक्रम् आरक्षं मध्यमं कपिः रक्षोऽधिपतिर्निर्दिष्टं ददर्शान्तःपुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावदं साभिः परिगाभिः समावृतं प्राकारवृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसंघुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा गजगजैः शुभैः वारणैश्च चतुर्दण्डैः स्वेदाभरणिचयोपमैः भूषितं रुचिरद्वारं मत्तैः च मृगभक्षिभिः रक्षितं सुमहावीर्यैः यातु धानैः सहस्रशः राक्षसाधिपतिर्गुप्तम् आविवेशगृहं कपिः सहेमजाम्बूर्णदचक्रवालं महार्घमुक्तामणिभूषितान्तं पराध्यकालागरुचन्दनाक्तं स रावणान्धपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे चतुर्थः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।